श्रीललिताष्टोत्तरशतनामावलिः ॐ ऐं ह्रीं श्रीं ॐ रजताचलशृङ्गाग्रमध्यस्थायै नमो नमः ॐ हिमाचलमहावंशपावनायै नमो नमः ॐ शङ्करार्धाङ्गसौन्दर्यशरीरायै नमो नमः लसन्मरगतस्वच्छविग्रहाय नमो नमः ॐ महातिशयसौन्दर्यलावण्यायै नमो नमः ॐ शशाङ्कशेखरप्राणवल्लभायै नमो नमः ॐ सदा पञ्चदशात्मैक्यस्वरूपायै नमो नमः ॐ वज्रमाणिक्यकटककिरीटायै नमो नमः ॐ ूरीतिलकोल्लासनितिलायै नमो नमः ॐ भस्मरेखाङ्कितलसन्मस्तकायै नमो नमः ॐ विकचाम्भोरुहदलोचनायै नमो नमः ॐ शरच्चाम्पेयपुष्पाभनासिकाजै नमो नमः ॐ लसत्काञ्चनदाटङ्कयुगलायै नमो नमः ॐ मणिदर्पणसङ्काशकपोलायै नमो नमः ॐ ताम्बूलपूरितस्मेरवदनायै नमो नमः ॐ सुपक्वदाडिबीबीजरदनायै नमो नमः ॐ कम्बुपूकसमच्छाय नमो नमः ॐ स्थूलमुक्ताफलोदारसुहारायै नमो नमः ॐ गिरीशबद्धमाङ्गल्यमङ्गलायै नमो नमः ॐ पद्मपाशाङ्कुशलसत्कराब्जायै नमो नमः ॐ सुवर्णकुम्भयुग्माभसुकुचायै नमो नमः ॐ रमणीयचतुर्बाहुसंयुक्तायै नमो नमः ॐ कनकाङ्गदकेयूरभूषितायै नमो नमः ॐ बृहत्सौवर्णसौन्दर्यवसनायै नमो नमः ॐ बृहन्नितम्बविलसद्रशनायै नमो नमः ॐ सौभाग्यजातशृङ्गारमध्यमायै नमो नमः ॐ दिव्यभूषणसन्दोहरञ्जितायै नमो नमः ॐ पारिजातगुणाधिक्यपदाब्दायै नमो नमः ॐ सुपद्मरागसङ्काशचरणायै नमो नमः ॐ कामकोटिमहापद्मपीठस्थायै नमो नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः ॐ सचामरमावाणीवीचितायै नमो नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः ॐ ूतेशालिङ्गनोद्भूतपुलकाङ्ग्यै नमो नमः ॐ अनङ्गजनकापाङ्गवीक्षणायै नमो नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमो नमः ॐ शचीमुख्यामरवधूसेवितायै नमो नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलायै नमो नमः ॐ अमृतादिमहाशक्तिसंवृतायै नमो नमः ॐ एकातपत्रसाम्राज्यदायिकायै नमो नमः ॐ सनकादिसमाराध्यपादुकायै नमो नमः ॐ देवर्षिभिस्तूयमानवैभवायै नमो नमः ॐ कलशोद्भवदूर्वासः पूजितायै नमो नमः ॐ मत्तेभवक्त्रषड्वक्त्रवत्सलायै नमो नमः ॐ चक्रराजमहायन्त्रमध्यवर्तिन्यै नमो नमः ॐ चिदग्निकुण्डसम्भूतसुदेहायै नमो नमः ॐ शशाङ्कखण्डसंयुक्तमकुटायै नमो नमः ॐ मत्तहंसवधूमन्दगमनायै नमो नमः वन्दारुजनसन्दोहवन्दितायै नमो नमः ॐ अन्तर्मुखजनानन्दफलदायै नमो नमः ॐ पतिव्रताङ्गनाभीष्टफलदायै नमो नमः ॐ अव्याजगरुणापूरपूरितायै नमो नमः ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमो नमः सहस्रसूर्यसंयुक्तप्रकाशायै नमो नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमो नमः ॐ हानिवृद्धिगुणाधिक्यरहितायै नमो नमः ॐ महापद्माटवीमध्यनिवासायै नमो नमः ॐ महापापौघपानां विनाशिन्यै नमो नमः ॐ दुष्टभीतिमहाभीतिभञ्जनायै नमो नमः ॐ समस्तदेवदनुजप्रेरकायै नमो नमः ॐ समस्तहृदयाम्भोजनिलयायै नमो नमः ॐ अनाहतमहापद्ममन्दिरायै नमो नमः ॐ सहस्रारसरोजातवासितायै नमो नमः ॐ पुनरावृत्तिरहितपुरस्थायै नमो नमः ॐ गायत्री सावित्री सन्नुतायै नमो नमः ॐ रमाभूमिसुताराध्यपदाब्जायै नमो नमः ॐ लोपामुद्रार्चितश्रीमच्चरणाय नमो नमः ॐ सहस्ररतिसौन्दर्यशरीरायै नमो नमः मात्रसन्तुष्टहृदयायै नमो नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमो नमः ॐ त्रिलोचनकृतोल्लासफलदायै नमो नमः ॐ श्रीसुधाब्धिमणिद्वीपमध्यगायै नमो नमः ॐ दक्षाध्वरविनिर्भेदसाधनायै नमो नमः भूतशोभितायै नमो नमः ॐ चन्द्रशेखरभक्तार्तिभञ्जनायै नमो नमः ॐ चैतन्यायै नमो नमः ॐ फलदायै नमो नमः ॐ सृष्टिस्थितितिरोधानसङ्कल्पायै नमो नमः ॐ श्रीषोडशाक्षरे मन्त्रमध्यगायै नमो नमः ओम् अनाद्यन्तस्वयम्भूतदिव्यमूर्त्यै नमो नमः ॐ भक्तहंसवते मुक्षनियोगायै नमो नमः ॐ मातृमण्डलसंयुक्तलितायै नमो नमः ॐ भण्डदैत्यमः सत्त्वनाशनायै नमो नमः ॐ क्रूरभण्डशिरच्छेदनिपुणायै नमो नमः ॐ सुखदायै नमो नमः ॐ चण्डमुण्डनिशुम्भादिखण्डनायै नमो नमः ॐ रक्ताक्षरक्तजिह्वादिशिक्षणायै नमो नमः ॐ महिषासुरदौर्वीर्यनिग्रहायै नमो नमः ॐ अभ्रकेशमहोत्साहकारणाय नमो नमः ॐ महेशयुक्तनटनतत्पराय नमो नमः ॐ निजभर्तृमुखाम्भोजचिन्तनायै नमो नमः ॐ वृषभध्वजविज्ञानभावनायै नमो नमः ॐ जन्ममृत्युजरारोगभञ्जनायै नमो नमः ॐ विधेयमुक्तविज्ञानसिद्धिदायै नमो नमः ॐ कामक्रोधादिषड्वर्गनाशनाजै नमो नमः ॐ राजराजार्चितपदसरोजायै नमो नमः ॐ सर्ववेदान्तसंसिद्धसुतत्वाजै नमो नमः ॐ श्रीवीरभक्तविज्ञाननिदानायै नमो नमः ॐ अशेषदुष्टदनुजसूदनायै नमो नमः ॐ साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमो नमः ॐ हयमेधाग्रसम्भूज्य महिमायै नमो नमः ॐ दक्षप्रजापतिसुता वेषाढ्यायै नमो नमः ॐ सुमबाणेक्षुकोदण्डमण्डितायै नमो नमः ओम् नित्ययौवनमाङ्गल्यमङ्गलायै नमो नमः ॐ महादेवसमायुक्तशरीरायै नमो नमः महा। ओम् महादेवरतौत्सुक्यमहादेव्यै नमो नमः महा। श्रीललिताष्टोत्तरशतनामावलिः सम्पूर्णा